नमस्काराय काराय नमो नमस्काराय नमो नमस्काराय नमो नमस्काराय नमः काराय नमो नमस्काराय काराय नमः संभवे संभवे नमस्काराय काराय नमः संभवे नमः संभवे संभवे नमो नमः संभवे च संभवे नमो नमः संभवे च शंभवे च शंभवे शंभवे च मयो भवे च शंभवे शंभवे च मयो भवे शंभव च शंभवे च मयो भवे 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 च नमो नमः च मयो भवे च नमः मया भय इति मयः भवे च नमो नमश्च नमस्तङ्कराय शङ्कराय नमश्च नमस्तङ्कराय नमस्तङ्कराय शङ्कराय नमो नमस्तङ्कराय च शङ्कराय नमो नमस्तङ्कराय च शङ्कराय च शङ्कराय शङ्कराय च मयस्कराय मयस्कराय च शङ्कराय शङ्कराय च मयस्कराय शङ्कराय शङ्कराय चमयस्कराय मयस्कराय च चमयस्कराय च चमयस्कराय च चमयस्कराय च मयस्कराय च चमयस्कराय मयस्कराय च नमो नमः मयस्कराय मयस्कराय च नमः मयस्कराय च मयस्कराय च नमो नमश्च नमः शिवाय शिवाय नमश्च नमः शिवाय नमः शिवाय शिवाय नमो नमः शिवाय च शिवाय नमो नमः शिवाय च शिवाय च शिवाय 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 च शिवतराय शिवतराय च शिवाय शिवाय च शिवतराय ॐ शान्तिः शान्तिः शान्तिः।